గజం కేవలం 500 రూపాయలతో 1210 గజాల భూమి కేవలం 6 లక్షలు మాత్రమే. శ్రీశేషశైలసునికేతన దివ్యమూర్తే నారాయణాచ్యుత హరే నలినాయతాక్ష లీలాకటాక్ష పరిరక్షిత సర్వలోక శ్రీవేంకటేశ మమ దేహి కరావలంబం. బ్రహ్మాదివందిత పదాంబుజ శంఖపాణి శ్రీమత్సుదర్శన సుశోభిత దివ్యహస్త కారుణ్యసాగర శరణ్య సుపుణ్యమూర్తే శ్రీవేంకటేశ మమ దేహి కరావలంబం. వేదాంత వేద్య భవసాగర కర్ణధార శ్రీపద్మనాభ కమలార్చిత పాద పద్మ లోకైక పావన పరాత్పర పాపహారిం శ్రీవేంకటేశ మమ దేహి కరావలంబం. లక్ష్మీపతే నిగమలక్ష్య నిజస్వరూప కామాదిదోష పరిహారక బోధదాయిన్ దైత్యాదిమర్దన జనార్దన వాసుదేవ శ్రీవేంకటేశ మమ దేహి కరావలంబం. తాపత్రయం హర విభోరభసామురారే సంరక్ష మాం కరుణయా సరసీరుహాక్ష మచ్చిష్యమిత్యనుదినం పరిరక్ష విష్ణో శ్రీవేంకటేశ మమ దేహి కరావలంబం. శ్రీజాతరూప నవరత్నలసత్కిరీట కస్తూరికాతిలకశోభిలలాట దేశ రాకేందుబింబవదనాంబుజవారిజాక్ష శ్రీవేంకటేశ మమ దేహి కరావలంబం. వందారులోకవరదానవచో విలాస రత్నాఢ్యహార పరిశోభిత కంబుకంఠ కేయూరరత్న సువిభాసి దిగంతరాల శ్రీవేంకటేశ మమ దేహి కరావలంబం. దివ్యాంగదాంకిత భుజద్వయ మంగళాత్మన్ కేయూరభూషణ సుశోభిత దీర్ఘబాహో నాగేంద్ర కంకణ కరద్వయ కామదాయిన్ శ్రీవేంకటేశ మమ దేహి కరావలంబం. స్వామిన్ జగద్ధరణ వారిధి మధ్యమగ్న మాముద్ధారయ కృపయా కరుణాపయోధే లక్ష్మీంశ్చ దేహి మమ ధర్మ సమృద్ధి హేతుం శ్రీవేంకటేశ మమ దేహి కరావలంబం. దివ్యాంగరాగ పరిచర్చిత కోమలాంగ పీతాంబరావృత తనూతరుణార్కభాస సత్యాంచనాభ పరిధాన సుపత్తుబంధ శ్రీవేంకటేశ మమ దేహి కరావలంబం. రత్నాఢ్యదామసు నిబద్ధ కటిప్రదేశ మాణిక్యదర్పణ సుసన్నిభజానుదేశ జంఘాద్వయేన పరిమోహిత సర్వలోక శ్రీవేంకటేశ మమ దేహి करावलम्बम्।
लोकैकपावनसरित्परिशोभिताङ्घ्रे त्वत्पाददर्शनदिने च ममाघमीस हार्दं तमश्च सकलं लयमापभूमन् श्रीवेङ्कटेश मम देहि करावलम्बम् कामादिवैरिनिवहोच्युत मे प्रयातः दारिद्र्यमस्य पगतं सकलं दयालु दीनं च मां समवलोक्य दयार्द्रदृष्ट्या श्रीवेङ्कटेश मम देहि करावलम्बम् श्रीवेङ्कटेशपदपङ्कजषट्पदेन श्रीमन्नृसिंहयतिनारचितं जगत्याम् ये तत्पठन्ति मनुजाः पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारेः। श्रीशेषशैलसुनिकेतन दिव्यमूर्ते नारायणाच्युत हरे नलिनायताक्ष लीलाकटाक्ष परिरक्षित सर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम् ब्रह्मादिवन्दितपदाम्बुजशङ्खपाणि श्रीमत्सुदर्शन सुशोभित दिव्यहस्त कारुण्यसागर शरण्य सुपुण्यमूर्ते श्रीवेङ्कटेश मम देहि करावलम्बम् वेदान्तवेद्य भवसागर कर्णधार श्रीपद्मनाभकमलार्चितपादपद्म लोकैकपावनपरात्परपापहारिन् श्रीवेङ्कटेश मम देहि करावलम्बम् लक्ष्मीपते निगमलक्ष्य निजस्वरूप कामादिदोषपरिहारक बोधदायिन् दैत्यादिमर्दन जनार्दन वासुदेव श्रीवेङ्कटेश मम देहि करावलम्बम् तापत्रयं हर विभोरभसामुरारे संरक्ष मां करुणया सरसीरुहाक्ष मच्चिष्यमित्यनुदिनं परिरक्ष विष्णो श्रीवेङ्कटेश मम देहि करावलम्बम् श्रीजातरूपनवरत्नलसत्किरीट कस्तूरिकातिलकशोभिललाटदेश राकेन्दुबिम्बवदनाम्बुजवारिजाक्ष श्रीवेङ्कटेश मम देहि करावलम्बम् वन्दारुलोकवरदानवचो विलास रत्नाढ्यहार परिशोभितकम्बुकण्ठ केयूररत्नसुविभासि दिगन्तराल श्रीवेङ्कटेश मम देहि करावलम्बम् दिव्याङ्गदाङ्कितभुजद्वयमङ्गलात्मन् केयूरभूषणसुशोभितदीर्घबाहो नागेन्द्रकङ्कणकरद्वयकामदायिन् श्रीवेङ्कटेश मम देहि करावलम्बम्
स्वामिन् जगद्धरणवारिधिमध्यमग्न मामुद्धारय कृपया करुणापयोधे लक्ष्मींश्च देहि मम धर्मसमृद्धिहेतुम् श्रीवेङ्कटेश मम देहि करावलम्बम्। दिव्याङ्गरागपरिचर्चितकोमलाङ्ग पीताम्बरावृततनूतरुणार्कभास सत्याञ्चनाभ परिधानसुपत्तुबन्ध श्रीवेङ्कटेश मम देहि करावलम्बम्। रत्नाढ्यदामसुनिबद्धकटिप्रदेश माणिक्यदर्पणसुसन्निभजानुदेश जङ्घाद्वयेन परिमोहितसर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम्। लोकैकपावनसरित्परिशोभिताङ्घ्रे त्वत्पाददर्शनदिने च ममाघमीश हार्दं तमश्च सकलं लयमापभूमन् श्रीवेङ्कटेश मम देहि करावलम्बम्। कामादिवैरिनिवहोच्युत मे प्रयातः दारिद्र्यमस्य पगतं सकलं दयालु दीनं च मां समवलोक्य दयार्द्रदृष्ट्या श्रीवेङ्कटेश मम देहि करावलम्बम्। श्रीवेङ्कटेशपदपङ्कजषट्पदेन श्रीमन्नृसिंहयतिनारचितं जगत्याम् एतत्पठन्ति मनुजाः पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारेः। श्रीशेषशैलसुनिकेतन दिव्यमूर्ते नारायणाच्युत हरे नलिनायताक्ष लीलाकटाक्ष परिरक्षित सर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम्। ब्रह्मादिवन्दितपदाम्बुजशङ्खपाणि श्रीमत्सुदर्शनसुशोभितदिव्यहस्त कारुण्यसागरशरण्यसुपुण्यमूर्ते श्रीवेङ्कटेश मम देहि करावलम्बम्। वेदान्तवेद्यभवसागरकर्णधार श्रीपद्मनाभकमलार्चितपादपद्म लोकैकपावनपरात्परपापहारिन् श्रीवेङ्कटेश मम देहि करावलम्बम्। लक्ष्मीपते निगमलक्ष्य निजस्वरूप कामादिदोषपरिहारक बोधदायिन् दैत्यादिमर्दन जनार्दन वासुदेव श्रीवेङ्कटेश मम देहि करावलम्बम्। तापत्रयं हर विभोरभसामुरारे संरक्ष मां करुणया सरसीरुहाक्ष मच्चिष्यमित्यनुदिनं परिरक्ष विष्णो श्रीवेङ्कटेश मम देहि करावलम्बम्।
श्रीजातरूपनवरत्नलसत्किरीट कस्तूरिकातिलकशोभिललाटदेश राकेन्दुबिम्बवदनाम्बुजवारिजाक्ष श्रीवेङ्कटेश मम देहि करावलम्बम्। वन्दारुलोकवरदानवचो विलास रत्नाढ्यहारपरिशोभितकम्बुकण्ठ केयूररत्नसुविभासि दिगन्तराल श्रीवेङ्कटेश मम देहि करावलम्बम्। दिव्याङ्गदाङ्कितभुजद्वयमङ्गलात्मन् केयूरभूषणसुशोभितदीर्घबाहो नागेन्द्रकङ्कणकरद्वयकामदायिन् श्रीवेङ्कटेश मम देहि करावलम्बम्। स्वामिन् जगद्धरणवारिधिमध्यमग्न मामुद्धारय कृपया करुणापयोधे लक्ष्मींश्च देहि मम धर्मसमृद्धिहेतुम् श्रीवेङ्कटेश मम देहि करावलम्बम्। दिव्याङ्गरागपरिचर्चितकोमलाङ्ग पीताम्बरावृततनूतरुणार्कभास सत्याञ्चनाभ परिधानसुपत्तुबन्ध श्रीवेङ्कटेश मम देहि करावलम्बम्। रत्नाढ्यदामसुनिबद्धकटिप्रदेश माणिक्यदर्पणसुसन्निभजानुदेश जङ्घाद्वयेन परिमोहितसर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम्। लोकैकपावनसरित्परिशोभिताङ्घ्रे त्वत्पाददर्शनदिने च ममाघमीस हार्दं तमश्च सकलं लयमापभूमन् श्रीवेङ्कटेश मम देहि करावलम्बम्। कामादिवैरिनिवहोच्युत मे प्रयातः दारिद्र्यमस्य पगतं सकलं दयालु दीनं च मां समवलोक्य दयार्द्रदृष्ट्या श्रीवेङ्कटेश मम देहि करावलम्बम्। श्रीवेङ्कटेशपदपङ्कजषट्पदेन श्रीमन्नृसिंहयतिनारचितं जगत्याम् एतत्पठन्ति मनुजाः पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारेः। श्रीशेषशैलसुनिकेतन दिव्यमूर्ते नारायणाच्युत हरे नलिनायताक्ष लीलाकटाक्ष परिरक्षित सर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम्। ब्रह्मादिवन्दितपदाम्बुजशङ्खपाणि श्रीमत्सुदर्शनसुशोभितदिव्यहस्त कारुण्यसागरशरण्यसुपुण्यमूर्ते श्रीवेङ्कटेश मम देहि
करावलम्बम् वेदान्तवेद्य भवसागरकर्णधार श्रीपद्मनाभकमलार्चितपादपद्म लोकैकपावनपरात्परपापहारिन् श्रीवेङ्कटेश मम देहि करावलम्बम् लक्ष्मीपते निगमलक्ष्य निजस्वरूप कामादिदोषपरिहारकबोधदायिन् दैत्यादिमर्दन जनार्दन वासुदेव श्रीवेङ्कटेश मम देहि करावलम्बम् तापत्रयं हर विभोरभसामुरारे संरक्ष मां करुणया सरसीरुहाक्ष मच्चिष्यमित्यनुदिनं परिरक्ष विष्णो श्रीवेङ्कटेश मम देहि करावलम्बम् श्रीजातरूपनवरत्नलसत्किरीट कस्तूरिकातिलकशोभिललाटदेश राकेन्दुबिम्बवदनाम्बुजवारिजाक्ष श्रीवेङ्कटेश मम देहि करावलम्बम् वन्दारुलोकवरदानवचो विलास रत्नाढ्यहार परिशोभितकम्बुकण्ठ केयूररत्नसुविभासि दिगन्तराल श्रीवेङ्कटेश मम देहि करावलम्बम् दिव्याङ्गदाङ्कितभुजद्वयमङ्गलात्मन् केयूरभूषणसुशोभितदीर्घबाहो नागेन्द्रकङ्कणकरद्वयकामदायिन् श्रीवेङ्कटेश मम देहि करावलम्बम् स्वामिन् जगद्धरणवारिधिमध्यमग्न मामुद्धारय कृपया करुणापयोधे लक्ष्मींश्च देहि मम धर्मसमृद्धिहेतुं श्रीवेङ्कटेश मम देहि करावलम्बम् दिव्याङ्गरागपरिचर्चितकोमलाङ्ग पीताम्बरावृततनूतरुणार्कभास सत्याञ्चनाभ परिधानसुपत्तुबन्ध श्रीवेङ्कटेश मम देहि करावलम्बम् रत्नाढ्यदामसुनिबद्धकटिप्रदेश माणिक्यदर्पणसुसन्निभजानुदेश जङ्घाद्वयेन परिमोहितसर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम् लोकैकपावनसरित्परिशोभिताङ्घ्रे त्वत्पाददर्शनदिने च ममाघमीस हार्दं तमश्च सकलं लयमापभूमन् श्रीवेङ्कटेश मम देहि करावलम्बम् कामादिवैरिनिवहोच्युत मे प्रयातः दारिद्र्यमस्य पगतं सकलं दयालु दीनं च मां समवलोक्य दयार्द्रदृष्ट्या श्रीवेङ्कटेश मम देहि करावलम्बम्
श्रीवेङ्कटेशपदपङ्कजषट्पदेन श्रीमन्नृसिंहयतिनारचितं जगत्याम् ये तत्पठन्ति मनुजाः पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारेः। श्रीशेषशैलसुनिकेतन दिव्यमूर्ते नारायणाच्युत हरे नलिनायताक्ष लीलाकटाक्ष परिरक्षित सर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम्। ब्रह्मादिवन्दित पदाम्बुजशङ्खपाणि श्रीमत्सुदर्शन सुशोभित दिव्यहस्त कारुण्यसागर शरण्य सुपुण्यमूर्ते श्रीवेङ्कटेश मम देहि करावलम्बम्। वेदान्तवेद्य भवसागर कर्णधार श्रीपद्मनाभकमलार्चित पादपद्म लोकैकपावन परात्पर पापहारिन् श्रीवेङ्कटेश मम देहि करावलम्बम्। लक्ष्मीपते निगमलक्ष्य निजस्वरूप कामादिदोषपरिहारक बोधदायिन् दैत्यादिमर्दन जनार्दन वासुदेव श्रीवेङ्कटेश मम देहि करावलम्बम्। तापत्रयं हर विभोरभसामुरारे संरक्ष मां करुणया सरसीरुहाक्ष मच्चिष्यमित्यनुदिनं परिरक्ष विष्णो श्रीवेङ्कटेश मम देहि करावलम्बम्। श्रीजातरूप नवरत्नलसत्किरीट कस्तूरिकातिलकशोभिललाटदेश राकेन्दुबिम्बवदनाम्बुजवारिजाक्ष श्रीवेङ्कटेश मम देहि करावलम्बम्। वन्दारुलोकवरदानवचो विलास रत्नाढ्यहार परिशोभित कम्बुकण्ठ केयूररत्नसुविभासि दिगन्तराल श्रीवेङ्कटेश मम देहि करावलम्बम्। दिव्याङ्गदाङ्कितभुजद्वयमङ्गलात्मन् केयूरभूषण सुशोभित दीर्घबाहो नागेन्द्रकङ्कणकरद्वय कामदायिन् श्रीवेङ्कटेश मम देहि करावलम्बम्। स्वामिन् जगद्धरणवारिधिमध्यमग्न मामुद्धारय कृपया करुणापयोधे लक्ष्मींश्च देहि मम धर्मसमृद्धिहेतुं श्रीवेङ्कटेश मम देहि करावलम्बम्। दिव्याङ्गरागपरिचर्चितकोमलाङ्ग पीताम्बरावृततनूतरुणार्कभास सत्याञ्चनाभ परिधान सुपत्तुबन्ध श्रीवेङ्कटेश मम देहि करावलम्बम्।
रत्नाढ्यदामसु निबद्धकटिप्रदेश माणिक्यदर्पणसुसन्निभजानुदेश जङ्घाद्वयेन परिमोहित सर्वलोक श्रीवेङ्कटेश मम देहि करावलम्बम्। लोकैकपावनसरित्परिशोभिताङ्घ्रे त्वत्पाददर्शनदिने च ममाघमीश हार्दं तमश्च सकलं लयमापभूमन् श्रीवेङ्कटेश मम देहि करावलम्बम्। कामादिवैरिनिवहोच्युत मे प्रयातः दारिद्र्यमस्य पगतं सकलं दयालु दीनं च मां समवलोक्य दयार्द्रदृष्ट्या श्रीवेङ्कटेश मम देहि करावलम्बम्। श्रीवेङ्कटेशपदपङ्कजषट्पदेन श्रीमन्नृसिंहयतिनारचितं जगत्याम् एतत्पठन्ति मनुजाः पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारेः।